गुरुभ्यो नमः श्रीमद्भगवद्गीता पदमूणवाध्यायं क्षेत्रक्षेत्रज्ञविभागयोगं पदव श्लोकम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः మద్భక్త ఏతద్విజ్ఞాయ ఈ ప్రకారముగా నీకు క్షేత్రము యొక్క స్వభావమును జ్ఞానము యొక్క అర్థమును మరియు జ్ఞాన విషయమును నేను తెలియజేశాను నా భక్తులు మాత్రమే దీనిని యథార్థముగా అర్థం చేసుకోగలరు అలా చేసిన పిదప వారు నా దివ్య స్వభావమునే పొందుతారు इति क्षेत्रम् इति क्षेत्रं तथा ज्ञानम् इति क्षेत्रं तथा ज्ञानम् ज्ञेयं ज्ञेयं चोक्तम् समासतः समासतः ज्ञेयं चोक्तं समासतः ज्ञेयं चोक्तं समासतः इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः

तथा ज्ञानम् ज्ञानम् इति क्षेत्रं तथा ज्ञानम् इति क्षेत्रं तथा ज्ञानम् ज्ञेयम् ज्ञेयम् चोक्तम् चोक्तम् समासतः समासतः ज्ञेयं, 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 ज्ञेयं चोक्तम् समासतः ज्ञेयं चोक्तं समासतः इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त मद्भक्ता एतद्विज्ञाय एतद्विज्ञाय मद्भक्त एतद्विज्ञाय मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते मद्भावायोपपद्यते मद्भावायोपपपपद्यते मद्भावायोपपद्यते

ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते मद्भावायोपपद्यते इति क्षेत्रं तथा ज्ञानम् इति तथा ज्ञानम् ज्ञेयं चोक्तं समासतः ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते मद्भावायोपपद्यते इति क्षेत्रं तथा ज्ञानम् ज्ञेयं चोक्तं समासतः इति क्षेत्रं तथा ज्ञानम् ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते इति क्षेत्रं तथा ज्ञानम् ज्ञेयं चोक्तं समासतः इति क्षेत्रं तथा ज्ञानम् ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते क्षेत्रं तथा ज्ञानम् ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते इति क्षेत्रं तथा ज्ञानम् ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावयोपपद्यते इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तम् समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते इति क्षेत्रम् तथा ज्ञानं ज्ञेयं चोक्तम् समासतः एतद्विज्ञायते इति क्षेत्रं तथा चोक्तम् समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते सर्वं श्रीकृष्णार्पणमस्तु